सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिह वन्दना मृत्योर्मुक्षीयमामृता ॐ सः जूं हौं ॐ हौं जूं सः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिह वन्दना मृत्योर्मुक्षीयमामृता ॐ सः जूं हौं ॐ हौं जूं सः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिह वन्दना मृत्योर्मुक्षीयमामृता ॐ यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिह वन्दना मृत्योर्मुक्षीयमामृता ॐ सः जूं हौं ॐ हौं जूं सः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिह वन्दना